चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरभि प्रभिन्नाभिः शम्भोः नवभिरभिमूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलयत्रिरेघाभिस्सार्धं तव शरणकोणाः भरिणताः तुदीयं सौन्दर्यम् तुहिनगिरिकन्नीतुलयितुं कवीन्द्राः कल्पन्ते कथमभिरिञ्चिप्रभृदयः भी यदा लोकौत्सुख्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अभिगिरिशसायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजटं तवा पाङ्गालोके पतितमनुधावन्दिशदशः गलद्विणीबन्धाः कुजकलशविस्रस्तसिचया हठा त्रुट्यत्काञ्च्यो विगलितदुकुलायुवतयः क्षिदौ षट्पञ्चाशद् पंजाश्यद, द्विसमधिकपञ्चाशदुदके हुदाशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशद् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्नाशुद्धां शशियुधजटाजूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृत्वा नत्वा कथमिव सदां सन्निदधदे मधुक्षीरद्राक्षा मधुरिमधुरीणाः भणितयः कवीन्द्राणां चेदः कमलवनबालातपरुचिं भजन् देहे सन्दः कदिचिदरुणामेव भवती विरिञ्चिप्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधधि सतां रञ्जनमी सवित्रीभिर्वाजां शशिमणिशिलाभङ्गरुजिभिः पशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुजिभिर्वाजोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिन अरुणिमनिमग्नं स्मरति यः भवन्दस्यत्र स्यहरिणशालीनयनाः सहोर्वश्या वश्याः कदि कदि न गीर्वाणगणिकाः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नां स्मरति यः भवन्दस्यत्रस्य ध्वनहरिणशालीनयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुजयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयदि रवीन्दुस्तनयुगां किरन्दीमङ्गेभ्यः किरणनिकुरुं वा मृदरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिवयः स सर्पाणां दर्पं शमयदि शगुन्दाधिवैव ज्वरप्लुष्टान् दृष्ट्या सुखयदि सुधाधारसिरया